ஸ்ரீ குலசேகர ஆழ்வார் அருளிச் செய்த ஸ்ரீ முகுந்தமாலா ஸ்தோத்திரம். குஷ்யதே யஸ்ய நகரே ரங்கயாத்ரா தினே தினே தமஹம் சிரசா வந்தே ராஜானம் குலசேகரம். श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्द। जयतु जयतु देवो देवकीनन्दनोऽयं जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः जयतु जयतु मेघश्यामलकोमलाङ्गः जयतु जयतु पृथ्वीभारनाशो मुकुन्दः। मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात्। नाहं वन्दे तव चरणयोः द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुं। रम्या रामा मृदुतनुलता नन्दनेनापि रन्तुं भावे भावे हृदयभवने भावयेयं भवन्तम्। नास्ता धर्मे नवसुनिचये नैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम्। एतत्प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु। दिवि वा भुवि वा ममास्तु वासः नरके वा नरकान्तकप्रकामम्। अवधीरितशारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि। कृष्णत्वदीयपदपङ्कजपञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः। प्राणप्रयाणसमये कपवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते। चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजं नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम्। करचरणसरोजे कान्तिमन्नेत्रमीने श्रममुषिभुजवीचि व्याकुले गाधमार्गे हरिसरसि विगाह्यापीयते जलौघं भवमरुपरि किन्नः खेदमद्य त्यजामि। सरसिजनयने सशङ्खचक्रे मुरभिधिमा विरमस्व चित्तरन्तुं सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम्। माभिर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरं यातनाः नामीनः प्रभवन्ति पापरिपवः स्वामीननुश्रीधरः। आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणं। लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः। भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां विषमविषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुपोतो नराणां। भवजलधिमगाधं दुस्तरं निस्तरेयं। कथमहमिति चेतो मास्मगाः कातरत्वं। सरसिजदृशि देवे तावकी भक्तिरेका नरकभिधिनिषण्णा तारयिष्यत्यवश्यम्। तृष्णातो ये मदनपवनो धूतमोहोर्मिमाले दारावर्ते तनयसहजग्राहसङ्घाकुले च संसाराख्ये महति जलधौ मज्जतां नस्त्रिधामन्। पादाम्बोजे वरद भवतो भक्तिनावं प्रयच्छ माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे। माश्रौषं श्राव्यबन्धं तव चरितमपास्य अन्यदाख्यानजातं। मास्मार्षं माधव त्वामपि भुवनपते चेतसा पन्नुवानान्। मा भुवं त्वत्सपर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि। जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरं। पाणिद्वन्द्वसमर्चयाच्युतकथाः श्रोत्रद्वयत्वं शृणु। कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम्। जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धन्नमाधोक्षजम्। हे लोकाः शृणुत प्रसूतिमरणव्याधेश्चिकित्सामिमां। योगज्ञाः समुदाहरन्ति मुनयो याम्याज्ञवल्क्यादयः। अन्तर्ज्योतिरमेयम् एकममृतं कृष्णाख्यमापीयतां। तत्पीतं परमौषधं वितनुते निर्वाणमात्यन्तिकम्। हे मर्त्याः परमं हितं शृणुत वो वक्ष्यामि सङ्क्षेपतः। संसारार्णवमापदूर्मि बहुलं सम्यक् प्रविश्य स्थिताः। नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुं। मन्त्रं सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः। पृथ्वीरेणुरणुः पयांसि कणिकाः फल्गुस्फुलिङ्गो नलः। तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः। क्षुद्रा रुद्रपितामह प्रभृतयः कीटाः समस्तासुराः। दृष्टे यत्र स तावको विजयते भूमावधूतावधिः। बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः। कण्ठेन स्वरगद्गदेन नयनेनोद्गीर्णबाष्पाम्बुना। नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम्। अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम्। हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते। हे कंसान्तक हे गजेन्द्र करुणापारेण हे माधव। हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष मां। हे गोपीजननाथ पालय परं जानामि न त्वां विना। भक्तापाय भुजङ्गगारुडमणिः त्रैलोक्यरक्षामणिः। गोपीलोचनचातकाम्बुदमणिः सौन्दर्यमुद्रामणिः। यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः। श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः। शत्रुच्छेदैकमन्त्रं सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रं। संसारोत्तारमन्त्रं समुपचिततमः सङ्घनिर्याणमन्त्रं। सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम्। जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्मसाफल्यमन्त्रम्। व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम्। दैत्येन्द्रार्तिकरौषधं त्रिभुवनी सञ्जीवनैकौषधं भक्तात्यन्तहितौषधं भवभयप्रध्वंसनैकौषधं श्रेयः प्राप्तिकरौषधं पिब मनः श्रीकृष्णदिव्यौषधम्। आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहं मेदश्छेदफलानि पूर्तविदयः सर्वे हुतं भस्मनी तीर्थानामवगाहनानि च गजस्नानं विना यत्पदद्वन्द्वाम्भोरुह संस्मृतिर्विजयते देवः स नारायणः। श्रीमन्नाम प्रोच्य नारायणाख्यं केन प्रापुर्वाञ्छितं पापिनोऽपि हानः पूर्वं वाक्प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादिदुःखम्। मज्जन्मनः फलमिदं मधुकैटभारे मत्प्रार्थनीयमदनुग्रह एष एव त्वद्भृत्य भृत्य परिचारक भृत्य भृत्य भृत्यस्य भृत्य इति मां स्मरलोकनाथ। नातेनः पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति। यं कञ्चित् पुरुषाधमं कतिपय ग्रामेशमल्पार्थदं सेवायै मृगयामहे नरमहो मूढावराका वयम्। मदनपरिहरस्थितिं मदीये मनसि मुकुन्दपदारविन्दधाम्नि हरनयनकृशानुना कृशोऽसि स्मरसि न चक्रपराक्रमं मुरारेः। तत्त्वं ब्रुवाणानि परं परस्मात् मधुक्षरन्तीव सतां फलानि प्रावर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायणगोचराणि। इदं शरीरं परिणामपेशलं पतत्यवश्यं श्लथसन्धिजर्जरं किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिब। दारावाराकरवरसुता ते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलं तावकी देवकी ते माता मित्रं बलरिपुसुतः त्वय्यतोऽन्यन्न जाने। कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम्। कृष्णे नामरशत्रवो विनिहताः कृष्णाय तुभ्यं नमः। कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम्। कृष्णे तिष्ठति सर्वमेतदखिलं हे कृष्ण रक्षस्व मां। तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकखिलत्वं संसारसागरनिमग्नमनन्तदीनम् उद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि। नमामि नारायणपादपङ्कजं करोमि नारायणपूजनं सदा वदामि नारायणनामनिर्मलं स्मरामि नारायणतत्त्वमव्ययम्। श्रीनाथ नारायण वासुदेव श्रीकृष्णभक्तप्रियचक्रपाणि श्रीपद्मनाभाच्युतकैटभारे श्रीरामपद्माक्ष हरे मुरारे अनन्तवैकुण्ठमुकुन्द कृष्ण गोविन्द दामोदर माधवेति वक्तुं समर्थोऽपि न वक्ति कश्चित्। अहो जनानां व्यसनाभिमुख्यं ध्यायन्ति ये विष्णुमनन्तमव्ययं हृत्पद्ममध्ये सततं व्यवस्थितं समाहितानां सतताभयप्रदं ते यान्ति सिद्धिं परमां च वैष्णवीम्। क्षीरसागरतरङ्गशीकरासारतारकित चारुमूर्तये भोगिभोगशयनीय शायिने माधवाय मधुविद्विषे नमः। यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्मशरावभूतां तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण। कुम्भे पुनर्वसौ जातं केरळे चोळपट्टने कौस्तुभांशं धराधीशं कुलशेखरमाश्रये।